हनुमान् सर्वधर्मज्ञ सर्वपीडाविनाशिने। उद्योगप्राप्तसिद्ध्यर्थं शिवरूपा नमोऽस्तु ते। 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 हनुमान् सर्वधर्मज्ञ सर्वपीडाविनाशिने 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 उद्योगप्राप्तसिद्ध्यर्थं शिवरूपा नमोऽस्तु ते। हनुमान् सर्वधर्मज्ञ सर्वपीडाविनाशिने। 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 उद्योगप्राप्तसिद्ध्यर्थं शिवरूपा नमोऽस्तु ते। हनुमान् सर्वधर्मज्ञा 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 सर्वपीडाविनाशिने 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 उद्योगप्राप्तसिद्ध्यर्थं शिवरूपा नमोऽस्तु ते। हनुमान् सर्वधर्मज्ञा सर्वपीडाविनाशिने। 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 उद्योगप्राप्तसिद्ध्यर्थं शिवरूपा नमोऽस्तु ते। ఇలాంటి మరిన్ని భక్తి గీతాల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసి ఈ వీడియోను షేర్ చేయండి.